ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तद्ममसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं मान् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमम शिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्घातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्वं चिन्मयः त्वं आनन्दमयस्वं ब्रह्ममयः त्वं सच्चिदानन्दा इत्योषि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं ततो जायते सर्वं जगदं तद्वशिष्ठति सर्वं जगदं त्वयि लयमेष्यति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारिणी वाक्प्रदानी त्वं गुणत्रयारतीतः त्वं देहत्रयारतीतः त्वं कालत्रयारतीतः त्वं मूलाधारस्थितोषि नित्यं त्वं शक्तिप्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों गणादिपूर्वमुच्चार्य वर्णादितरणन्तरन् अनुस्वारा परतरः अर्धेन्दुलसितं तारेण रुद्रम् एकत्वमनुस्वरूपं ककारा पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारा शान्तरूपं बिन्दुत्तररूपं नागसन्धानं सहिता सन्धिः सैषा गणेशविद्या गणकऋषि निश्चिद्गायत्री चण्डः गणपति देवता ॐ गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो जन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वर्दं हस्ते बिभ्राणं मुक्षध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुविक्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणवर्जितम् आदिभूतं च सृष्ट्यातो प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनावरा नमो ग्रातपतये नमो गणपतये
नमः प्रथमपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देवी नमो नमः।